पूर्णाय वराहाय दत्तात्रेयाय ॐ भूम्यै नमः। भूमिर्भुम्नाथर्वरिणान्तरिक्षं महित्वापस्तेजे देवतिथेऽग्निमन्नाध्यायाय दे आयज्ञो विश्वरक्तमेतसन्मातरं पुनः इदं च प्रयन्तस्य वहदिवं श्रद्धां भाक्पतुङ्गाय विषये प्रत्यस्सर्वः दत्तभिः यस्य विद्महे सर्वसिद्धये च धीमहि तन्नो पक्षिराजाय विद्महे वक्रतुण्डाय धीमहि तन्नो गरुडः प्रचोदयात्। सर्वकामदुःखे देवि सर्वतीर्थनिषेविनि पावनानि सर्वश्रेष्ठदेवि तुभ्यं नमोऽस्तुते। ॐ नमो भगवते पाञ्चजन्याय महाशङ्काय सर्वभातालवासन षट्। ॐ नमो भगवते गदाय भावरूपिण्ये तोमोदत्ते हुं फट् स्वाहा। कलशस्य मुखे विष्णुकण्ठे रुद्रस्यमाक्षदामूले दत्तस्य ब्रह्मा मध्ये मातृगणासुरा उक्षेतु सागरः सर्वे सप्तद्वीपवसुन्धरा ऋग्वेदस्य यजुर्वेदश्च सामवेदः दर्वणः अङ्गौ ससहिता सर्वे कलशस्थमाक्षदात्त गायत्री सावित्री शान्तिपुष्टिकरे तदा आयान्तु देवपूजार्थम् अभिषेकार्थं नागरादिमं मे गङ्गे यमुने सरस्वती सुतोमन्दरतापविष्णया असिज्ञया मरुद्देवतस्याचके वेषमया शुशूमया। गङ्गे च यमुने चैव गोदावरि सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। देवाय विश्वाय मत्स्याय वामनाय कृष्णाय सङ्कर्षणाय कुर्माय ग्रहाणां दत्तात्रेयाय प्राज्ञाय प्रद्युम्नाय अनिर्देवत्तं मध्ये वर्णदेवतं पृष्ठे प्रजापतिर्विद्यादग्रे गङ्गां सरस्वतीं त्रैलोक्यां तीर्थानि वासुदेवभूतं चक्षुभव्यं दामदद्वस्येषां जगन्नेनातिरोहति अनेकरत्नसंयुक्तं नानामणिगणाविदं भावितं हेममयं दिव्यासनं प्रतिगृह्यतां श्रीमन्नारायणाय नमः। आसनार्थे पुष्पं समर्पयामि आचमनीयं जलं समर्पयामि। तस्माज्जिज्ञासरोदं वृषदाज्यं कुसुमां चक्रे सायज्ञानराण्यान्यास्यै मन्दाकिन्यस्तु यद्वारि सर्वपापं हरं सुखं दैवं कल्पितं देवं स्नानार्थं प्रतिगृह्यतां श्रीमन्नारायणाय नमः। स्नानीयं जलं समर्पयामि। ॐ स्नानीयं जलं समर्पयामि। स्नानान्ते आचमनीयं जलं समर्पयामि। स्नानान्ते आचमनीयं जलं समर्पयामि। पयः पृथिव्यां पय औषधीषु पयोदिभ्यान्तरिक्षपयोदाः पयस्वरीपदं सन्तु मह्यं कामेन समुत्पन्नं सर्वेषां जीवनं परं पावनहेग्निहेतुश्च पयस्नानार्थम् अर्पितं श्रीमन्नारायणाय नमः। पयस्नानं समर्पयामि भयभावितं समर्पयामि। अधिकृपन्नो कारणं जिष्णोरवस्यवादेन सर्वभीमोऽङ्काकरत्आयुर्विंशदायुः पयस्तस्तसमुद्भूतं मधुरालं चरित्रं दद्यानीतं मया देवं स्नानार्थं प्रतिगृह्यतां श्रीमन्नारायणाय पदस्नानं समर्पयामि। भावे जलं समर्पयामि। विसर्जितपावानि पिबतामसद्भसत्पावानि पिबन्तरिक्षस्य अविरसस्वाहा दिशब्दिशब्दिशब्दिभय स्वाहा। नवनीतसमुत्पन्नं सर्वदन्तोषकारणं घृतं तुभ्यं प्रदास्यामि स्नानार्थं प्रतिगृह्यतां श्रीमन्नारायणाय नमः। घृतस्नानं समर्पयामि। महाविष्णुं ज्वलन्तं सर्वतों